चतुर्विंशः सर्गः। रामखरफलसन्निकर्षः। आश्रमं प्रति याते तु खरे वरपराक्रमे तानैवोत्पातिकान् रामः सह भ्रात्रा ददर्शः। तानुत्पातान् महाघोरानुत्थितान् रोमहर्षणान् प्रजानामहितान् दृष्ट्वा रामो लक्ष्मणमब्रवीत्। इमान् पश्य महाबाहो सर्वभूतापहारिणः समुत्थितान् महोत्पातान् संहर्तुं सर्वराक्षसान् अमी रुधिरधारास्तो विसृजन्तः खरस्वनाः व्योम्निमेघा विवर्तन्ते परुषा गर्दभारुणाः सधूमाश्च शराः सर्वे मम युद्धाभिनन्दिनः रुक्मपृष्ठानि चापानि विवेष्टन्ते च लक्ष्मण यादृशा इह कूजन्ति पक्षिणो वनचारिणः अग्रतो न भयं प्राप्तं संशयो जीवितस्य च सम्प्रहारस्थो सुमहान् भविष्यति न संशयः अयमाख्याति मे बाहुस्फुरमाणो मुहुर्मुहुः सन्निकर्षे तु नः शूर जयं शत्रोः पराजयं सप्रभञ्च प्रसन्नञ्च तव वक्त्रं हि रक्ष्यते उद्यतानां हि युद्धार्थं येषां भवति लक्ष्मण निष्प्रभं मदनं तेषां भवत्यायुः परीक्षये रक्षसां नर्दतां घोरश्रूयते च महाध्वनिः आहतानां च भैरीणां राक्षसैः क्रूरकर्मभिः अनागतविधानं तु कर्तव्यं शुभमिच्छता आपदं शङ्कमानेन परुषेण विपश्चिता तस्मात् गृहीत्वा वैदेहीं शरपाणिर्धनुर्धरः गुहामाश्रयचैलस्य दुर्गां पादपसङ्कुलां प्रतिकूलितुमिच्छामि न हि वाक्यमिदं त्वया शापितो मम पादाभ्यां गम्यतां वत्समाचिरं त्वं हि शूरश्च बलवान् हन्याह्येतान्न संशयः स्वयं तु हन्तुमिच्छामि सर्वानेव निशाचरान् एवमुक्तस्तु रामेण लक्ष्मणः सह सीतया शरानादाय चापञ्च गुहां दुर्गां समाश्रयत् तस्मिन् प्रविष्टे तु गुहां लक्ष्मणे सह सीतया हन्त निर्युक्तमित्युक्त्वा रामः कवचमाविशत् स तेनाग्निनिकाशेन कवचेन विभूषितः बभूव रामस्तिमिरे विधूमोऽग्निरिवोत्थितः स चापमुद्यम्य महच्चरानादाय वीर्यवान् बभूवावस्थितस्तत्र ज्यास्वनैः पूरयन् दिशः ततो देवाः स गन्धर्वाः सिद्धाश्च सहचारणैः समेयुश्च महात्मानो युद्धदर्शनकाङ्क्षिणः ऋषयश्च महात्मानो लोके ब्रह्मर्षिसत्तमाः समेत्य चोचुः सहिता अन्योन्यं पुण्यकर्मणः स्वस्ति को ब्राह्मणेभ्योऽस्तु लोकानां येभिसङ्गताः जयतां राघवो युद्धे पौलस्त्यान् रजनीचरान् चक्रहस्तो यथा युद्धे सर्वान् सुरपुङ्गवान् एवमुक्त्वा पुनः प्रोचुरालोक्य च परस्परं चतुर्दशसहस्राणि रक्षसां भीमकर्मणा एकश्च रामो धर्मात्मा कथं युद्धं भविष्यति इति राजर्षयसिद्धाः सगणश्च द्विजर्षभाः जातकौतूहलास्तस्थुः विमानस्थाश्च देवताः आविष्टं तेजसा रामं सङ्ग्रामशिरसि स्थितं दृष्ट्वा सर्वाणि भूतानि भयाद्विव्यथिते तदा रूपमप्रतिमं तस्य रामस्याक्लिष्टकर्मणः बभूव रूपं क्रुद्धस्य रुद्रस्येव पिनाकिनः इति सम्भाष्यमाणे तु देवगन्धर्वचारणैः तातो गम्भीरनिह्रादं घोरवर्मा युधध्वजम् अनेकं यातुधानानां समन्तात् प्रत्यदृश्यत सिंहनादं विसृजत मन्योन्यमभिगर्जतां चापानि विस्फारयतां जृम्भतां चाप्यभीक्ष्णशः विप्रघुष्टस्वनानां च दुन्दुभिश्चापि निघ्नतां तेषां सुतुमुलः शब्दः पूरयामास तद्वनं तेन शब्देन वित्रस्ताः श्वापदावनचारिणः द्रुद्रुर्वुर्यत्र निःशब्दं पृष्ठतो न व्यलोकयन् तत्त्वनीकं महावेगं रामं समुपसर्पत धृतनानाप्रहरणं गम्भीरं सागरोपमं रामोऽपि चारयञ्चक्षुः सर्वतोरणपण्डितः ददर्शकरसैन्यं तद् युद्धाभिमुखमुत्थितं वितत्य च धनुर्भीमं तूण्याश्चोद्धृत्य सायकान् क्रोधमाहारयत्तीव्रं वधार्थं सर्वरक्षसां दुष्प्रेक्षस्वभवत्क्रुद्धो युगान्ताग्निरिवज्ज्वलन् तन्दृष्ट्वा तेजसाविष्टं प्राद्रवन्वनदेवताः तस्य क्रुद्धस्य रूपं तु रामस्य ददृशे तदा दक्षस्येव कृतं हन्तुमुद्यतस्य पिनाकिनः तत्कार्मुकैराभरणैर्ध्वजैश्च
तैः वर्मभिश्चाग्निसमानवर्णैः बभूव सैन्यं पीशिताशनानां सूर्योदये नीलमिवाभ्रबृन्दम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अरण्यकाण्डे रामखरबलसन्निकर्षो नाम चतुर्विंशः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।